ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता षोडशोऽध्यायः। षोडशोऽध्यायः। दैवासुरसम्पद्विभागयोगः। दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच श्रीभगवानुवाच त्रिविधं नरकस्येदम् त्रिविधं नरकस्येदम् द्वारन्नाशनमात्मनः। द्वारन्नाशनमात्मनः। कामक्रोधस्तथा लोभः। कामः क्रोधस्तथा लोभः। तस्मादेतत्त्रयं त्यजेत्। तस्मादेतत्त्रयं त्यजेत्। त्रिविधं नरकस्येदं द्वारन्नाशनमात्मनः। त्रिविधं नरकस्येदम् द्वारन्नाशनमात्मनः। कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। त्रिविधं नरकस्येदं द्वारन्नाशनमात्मनः। कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। त्रिविधं नरकस्येदम् द्वारन्नाशनमात्मनः। कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। एतैर्विमुक्तः कौन्तेय एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः। आचरत्यात्मनः श्रेयः। ततो याति परां गतिम्। ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः। आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। यः शास्त्रविधिमुत्सृज्य यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः। वर्तते कामकारतः न स सिद्धिमवाप्नोति। न स सिद्धिमवाप्नोति। न सुखं न परां गतिम्। न सुखं न परां गतिम्। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति। न सुखं न परां गतिम्। न स सिद्धिमवाप्नोति। न सुखं न परां गतिम्। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः। न स सिद्धिमवाप्नोति। न सुखं न परां गतिम्। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति। न सुखं न परां गतिम्। तस्माच्छास्त्रं प्रमाणन्ते। तस्माच्चास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ।
कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तम् ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुमिहार्हसि कर्म कर्तुमिहार्हसि तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ तस्माच्चास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि तस्माच्चास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहो रजस्तमः ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। हरिः ओम तत्सत्। हरिः ओम तत्सत्।